नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। भारतीयनिर्वाचन आयोगेन निर्वाचनदिनाङ्कस्य घोषणा कृता। ओडिशाप्रदेशे 4 पर्यायेषु मतदानं भविष्यति। समग्रदेशे जून् मासस्य 4 दिनाङ्के निर्वाचनफलस्य घोषणा भविष्यति। राज्यमन्त्रिमण्डलस्य बृहत् निष्पत्तिः अमीन अधिकारिणां पदोन्नति भविष्यति। प्रधानमन्त्री सूर्यगृहयोजनायाः लोकप्रियता वृद्धिः भवति। 1 कोटि परिवाराः पञ्जीकरणं कृतवान्। पूर्वनिर्धारितसमये 10मपरीक्षाफलस्य प्रकाशः भविष्यति। सप्ताहमध्ये छात्राः प्रमाणपत्रं प्राप्स्यन्ति। नागरिकता संशोधनम् अधिनियमं विरोधं कृत्वा असदुद्दीन अवैसी सर्वोच्चन्यायालये उपस्थितः अभवत्। विशिष्टा कण्ठशिल्पी अनुराधा पौडवाल भारतीयजनतादले सम्मिलिता अभवत्। रामनवमी निमित्तम् अयोध्यायाः राममन्दिरस्य द्वारं भक्तानां कृते दिवारात्रं मुक्तं भविष्यति। श्रीलङ्का-बाङ्ग्लादेशयोर्मध्ये एकदिवसीय क्रिकेट् क्रीडायां श्रीलङ्का विजयं कृतवान्। इति वार्ताः। धन्यवादः।